नमो नमः। स्वागतं सर्वेषां। हिमालयस्य उपरि भागे इदानीं भ्रमणं वयं कुर्मः। तत्र उपरिभागात् अधः पश्यामश्चेत् नैके सुन्दरदृश्याः तत्र दृश्यन्ते। एतद् भवन्तः पश्यन्तु कथम् अस्ति मनोहरदृश्यः। अस्मिन् दृश्ये अधोभागे आकाशस्य भागः, वयम् उपरि भवामः। अस्मिन् चन्द्रवदनी मातुः दर्शने आनन्दं प्राप्तं वयम्। अतः मनोहरदृश्यं शैत्यम् एवं आकाशस्य ऊर्ध्वभागे तत्र स्थित्वा एतद् अतीव मनोहरदर्शनं वारं वारं जातम् इति पश्यन्तु भवन्तः कथं हिमालयस्य दृश्यः। एतादृश न्यूनम् एव